योगायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योगो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योगायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वा वायोरायतनम् आयतनवान् भवति आपो वै वायोरायतनं वेद आयतनवान् भवति य एवं वेद योगायतनं वेद आयतनवान् भवति असौ वैकपन्नपामायतनम् आयतनवान् भवति यो अमुष्यतमः आयतनं वेद आयतनवान् भवति आपो वै अमुष्यतमः आयतनम् आयतनवान् भवति य एवं वेद योगायतनं वेद आयतनवान् भवति चन्द्रमावायतनम् आयतनवान् भवति यश्चन्द्रमसा आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमसा आयतनम् आयतनवान् भवति य एवं वेद योगायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणि आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणि